ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यं ग्रन्थं पठन्तः स्मः। ग्रन्थस्यास्य स्त्रीप्रत्ययप्रकरणं गतपाठे अस्माभिः सम्पन्नतां प्रति नीतं। बालमनोरमा व्याख्यापुरस्सरम्। तत्र आदौ अस्माभिः सूत्रं पठितं तद्धिताः इति, अधिकारसूत्रमिदं पठितं। तदनन्तरम् इदं तत्र चर्चितं यत् इतः आरभ्य पञ्चमाध्यायस्य समाप्तिं यावत् अयम् अधिकारः गच्छति। तदनन्तरं योनस्तिः इति सूत्रं पठितं। युवन् शब्दात् तिप्रत्ययः स्यात् स च तद्धितः। लिङ्गविशिष्टपरिभाषया सिद्धे तद्धिताधिकारः उत्तरार्थः इति तत्र उक्तं। युवतिः इति रूपं साधितं। किञ्च प्रातिपदिकग्रहणलिङ्गविशिष्टस्यापि ग्रहणम् इत्यनया परिभाषयैव युवन् इति शब्दात् तिप्रत्यये सिद्धे, अथवा नैव, तत्र तिप्रत्ययान्तात् सुप्रत्यये सिद्धे प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषायाः अनित्यता ज्ञाप्यते इति तत्र अस्माभिः शब्देन्दुशेखरे केषाञ्चन अपरेषाम् आचार्याणां मतं पुरस्कृत्य दृष्टं। ततः तत्र युवतिः इति उदाहरणं दृष्टम्। अनुपसर्जनादेव भवति। उपसर्जने तु बहुयुवन् इत्यस्य बहुयुवा इति डावन्ततया रूपाणि अथवा राजन् शब्दवत् रूपाणि तत्र ज्ञेयानि। युवती इति दीर्घ ईकारान्तः यः प्रयोगः भवति स तु यौतेः शत्रन्तात् ङीपि सिद्धः भवति इति तत्र उक्तम्। एतावान् विषयः गतपाठस्य अन्ते गते पाठे अस्माभिः दृष्टः। अयं च 37 अन्तिमश्च पाठः स्त्रीप्रत्ययप्रकरणस्य आसीत्। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अपि इत्थमासन्। पतिं सुखेन मिश्रयन्ति योषिदुच्यते। अन्ये तु युधातोः औणादिके बाहुलकात् तु प्रत्यये कतु प्रत्यये कित्वात् गुणाभावे उङि उगित्वात् ङीपि युवतीशब्दः सिद्ध्यतीत्याहुः इति पठितम्। अधुना वयम् अग्रिमे प्रकरणे प्रविशामः। मित्राणि, अग्रिमं प्रकरणं भवति कारकप्रकरणं। तत्र कारकप्रकरणम् अतीव मुख्यं प्रकरणं। पाणिनीयस्य अष्टकस्य भवति। तत्र यद्यपि सर्वस्यापि प्रकरणस्य स्वकीयं वैशिष्ट्यं वर्तते एव, विशिष्य कारकप्रकरणं तावत् पाणिन्यष्टकस्य अथवा पाणिनेः अष्टिका या अष्टाध्यायी वर्तते तस्याः तत्र अष्टाध्याय्याः हृदयभूतं प्रकरणम् इदं भवति कारकप्रकरणम्। तत्र कारकप्रकरणस्यास्य अस्माकं क्रमे प्रथमः एषः पाठः आरब्धो भवति। आदौ तावत् इतः पूर्वं वयं सूत्रस्य आरम्भं कुर्याम। ततः पूर्वं केचन अत्र आधारभूताः विषयाः अस्माभिः चर्च्यन्ते। तत्र कारकस्य का परिभाषा, किं नाम कारकम्
किञ्च नामान्तरम् अस्य प्रकरणस्य भवति इति चापि अस्माभिः अत्र विचारणीयम् अस्ति। तत्र क्रियां करोति अथवा करोति, क्रियां निर्वर्तयति इति कारकम्। एवं खलु? यत् क्रियां करोति अथवा क्रियायाः निष्पत्तौ निमित्तत्वेन वा तिष्ठति तत् कारकं भवति। निवर्तयति नाम क्रियां साधयति, क्रियां करोति, तत् कारकं भवति। क्रियां साधयति अथवा क्रियासिद्धौ सहायकं वा भवति, तत् कारकं भवति। क्रियां साधयति इति कृत्वा साधनम् इति अपि कारकस्य नामान्तरं वक्तुं शक्यते, अथवा साधनम् इत्यस्य एव नामान्तरं भवति कारकम् इति। करोति क्रियाम् अथवा निर्वर्तयति इति कारकम् इति एका परिभाषा, नाम लक्षणमुच्यते कारकम् इत्येतस्य। क्रियान्वयि कारकम् इति च उच्यते। नाम क्रियायां क्रियया वा साक्षात् अन्वयः यस्य भवति तत् कारकं भवति, अथवा क्रियाजनकं कारकं, क्रियायाः जनकं वा कारकं भवितुम् अर्हति। तत्र कारकाणि षट् भवन्ति: कर्ता, कर्म, करणं, सम्प्रदानम्, अपादानम्, अधिकरणम् इति। एवं खलु? तत्र कर्ता, स्वतन्त्रः कर्ता इति अग्रे पठिष्यते अस्माभिः। रामः गच्छति अथवा देवदत्तः गच्छति इत्यादिषु रामः, देवदत्तः इत्यादयः कर्तारः भवन्ति। कः नाम कर्ता इति तु नाम शास्त्रदृष्ट्या कर्तुः किं निर्वचनं, किं लक्षणम् उक्तम् इति चेत् स्वतन्त्रः कर्ता इत्यत्र अग्रे अस्माभिः पठिष्यते। कर्म इति द्वितीयं कारकं भवति। आं, कर्ता च यः वर्तते, कर्तरि प्रथमा अपि भवति, तृतीया अपि भवति। तत्र उक्ते कर्तरि प्रथमा भवति, अनुक्ते कर्तरि तृतीया भवति इति वयमग्रे पठिष्यामः। कर्मकारकं भवति। तत्र कर्मणि द्वितीया भवति। देवदत्तः ग्रामं गच्छति, कर्तुरीप्सिततमं कर्म इत्यनेन किं नाम कर्म इति अस्माभिः अग्रे पठिष्यते विस्तरेण। करणकारकं तत्र साधकतमं करणम् इति अग्रे पठिष्यते। देवदत्तः वाहनेन ग्रामं गच्छति, तत्र वाहनं करणभूतं वर्तते। प्रक्रियासिद्धौ अतीव सहायकं यद्भवति तत् करणम् इत्युच्यते। करणे तृतीया भवति, कर्मणि द्वितीया भवति इत्युक्तम्। अनुक्ते कर्मणि द्वितीया भवति, उक्ते कर्मणि तु प्रथमा भवति। एवं करणे तृतीया विभक्तिः भवति, अनुक्ते करणे तृतीया विभक्तिः। तत्र अनुक्ते नाम किं तत्सर्वम् अग्रे स्पष्टीकरिष्यते। अनभिहिते इति अधिकारे एव एकः आरप्स्यते अग्रे। चतुर्थं कारकं भवति सम्प्रदानकारकं। क्रियया कर्मणा यमभिप्रैति स सम्प्रदानम् इति अग्रे वक्ष्यते। मुख्यं सूत्रं सद्यः अत्र परिचयदृष्ट्या मया उच्यमानं वर्तते। कदाचित् कस्यचित् कारकस्य एकमेव सूत्रमिति न, अथवा एक एव प्रकारः इति न, बहवः प्रकाराः बहुभिः सूत्रैः अग्रे वक्ष्यते। सः सम्प्रदानसंज्ञाविधायकं कर्मणा यमभिप्रैति सम्प्रदानम् इत्येव न, अन्यानि अपि सूत्राणि वर्तन्ते, तानि अग्रे पठिष्यन्ते। एवं कर्मकारकविधायकम् एकमेव सूत्रमिति न, अग्रे पठिष्यन्ते। एवं पञ्चमं कारकं भवति अपादानकारकम् इति। तत्र ध्रुवमपायेपादानम् इति अग्रे पठिष्यते। ततः तत्र अधिकरणकारकं भवति। आं, तत्र कर्मणि अनुक्ते कर्मणि द्वितीया भवति, अनुक्ते करणे तृतीया भवति, सम्प्रदाने चतुर्थी भवति, अपादाने पञ्चमी भवति। तत्सर्वम् अग्रे पठिष्यते।
ततः षष्ठीविभक्तिः भवति वस्तुतः षष्ठीसम्बन्धे भवति परन्तु सम्बन्धस्य कारकत्वं न भवति तद् किञ्चित् अधुना वदिष्यामः किञ्चित् अग्रे वक्ष्यते षष्ठं कारकं वस्तुतः अधिकरणम् इत्येव अधिकरणे सप्तमी विभक्तिः भवति अग्रे पठिष्यते तत्र आधारोऽधिकरणम् इत्यनेन अग्रे वक्ष्यते तत्र सम्बन्धः कश्चन भवति यस्मिन् षष्ठी विभक्तिः भवति एतावता अस्माभिः षड्भिः कारकैः षण्णां विभक्तीनामपि किञ्चित् आनुषङ्गिकतया चर्चा कृता नाम कर्तरि चेत् प्रथमा एवमेव कर्मणि द्वितीया करणे तृतीया सम्प्रदाने चतुर्थी अपादाने पञ्चमी अधिकरणे सप्तमी पञ्चम्याः अनन्तरं षष्ठी अपि काचित् विभक्तिः भवति सा विभक्तिः कस्मिन् भवति चेत् सम्बन्धे भवति यथा कर्मणि द्वितीया भवति करणे तृतीया भवति इतिवत् सम्बन्धे षष्ठी विभक्तिः भवति एवं खलु परन्तु सम्बन्धस्य कारकत्वं न भवति कुतः यतोहि यानि लक्षणानि उक्तानि किं क्रियां करोति क्रियां निर्वर्तयति इति कारकं क्रियान्वयिकारकं साक्षात् क्रियाजनकं कारकम् इति यानि लक्षणानि उक्तानि तानि सम्बन्धेन अन्तर्भवति यथा क्रियाजनकं कारकम् अथवा क्रियान्वयिकारकं क्रियया सम्बध्यते साक्षात् यस्य क्रियया सम्बन्धः भवति तत्कारकं भवति इति यदुच्यते तद् सम्बन्धे सा योग्यतैव न भवति यथा दशरथस्य पुत्रः गच्छति एवं खलु पुत्रः गच्छति दशरथः गच्छति वा न खलु गमनक्रिया या वर्तते तत्र अन्वयः नाम सम्बन्धः वर्तते पुत्रस्य दशरथस्य सम्बन्धः एव नास्ति वा न वा दशरथस्य सम्बन्धः नास्ति इति कृत्वैव सम्बन्धस्य कारकत्वं न भवति एवं खलु क्रियया यस्य साक्षात् सम्बन्धः साक्षात् क्रियायाम् अन्वयः यस्य तस्य एव कारकत्वम् इति उच्यते एवं खलु इति कश्चन विशेषः अत्रत्यः वर्तते अयमेव विशेषः अस्माभिः समग्रे अपि अस्मिन् प्रकरणे पठनीयः वर्तते आहत्य षट् कारकाणि सप्त विभक्तयः अस्मिन् प्रकरणे पठिष्यन्ते तत्र विभक्तीनाम् अर्थाः अत्र प्रकरणे उच्यन्ते इति कृत्वा इदं प्रकरणं विभक्त्यर्थप्रकरणम् इति नाम्नापि ज्ञायते एवं खलु यतोहि यथा द्वितीया क्वचित् दृश्यमाना वर्तते कः अर्थः इति चेत् तत्र अस्माकं कारकज्ञानमस्ति चेत् वयं झटिति वदामः आम् अत्र कर्मणि द्वितीया वर्तते कर्म अवगन्तव्यः तर्हि तया द्वितीयया कर्मणः अर्थः अवगतः भवति कर्मणः बोधः तत्र जायमानः भवति एवं खलु यदि कारकद्वितीया विभक्तिः तत्र वर्तते एवं विभक्तीनामपि प्रकाराः अस्माभिः पठिष्यन्ते कारकविभक्तिः एका भवति उपपदविभक्तिः अपरा भवति सा उपपदविभक्तिः अस्माभिः अग्रे पठिष्यते कारकविभक्तिः तु यथा नाम रामः गच्छति रामः इति प्रथमा वर्तते कर्तरि कारके प्रथमा वर्तते तदनन्तरं देवालयं गच्छति अत्र देवालयः कर्म वर्तते अतः तत्र द्वितीया वर्तते वाहनेन नगरं गच्छति वाहनं तत्र करणं वर्तते अतः तृतीया विभक्तिः भवति एवं खलु तत्र बालकाय ददाति इत्यत्र बालकः सम्प्रदानं भवति अतः तत्र चतुर्थी विभक्तिः भवति तत्र चतुर्थी श्रूयते यदि तर्हि सम्प्रदानार्थस्य अवगमनं भवति सम्प्रदानार्थः तत्र अवगतः भवति एवमेव वृक्षात् पत्रं पतति इत्यत्र वृक्षात् इत्यत्र अपादानत्वं भवति नाम अपादाने पञ्चमी विभक्तिः भवति पञ्चम्याः श्रवणात् तत्र अपादानार्थः अवगतः भवति एवमेव षष्ठीं दृष्ट्वा सम्बन्धस्य अर्थः सप्तमीं दृष्ट्वा अधिकरणस्य च अर्थः अवगतः भवति इति कृत्वा
तत्र कर्ताकर्मकरणसम्प्रदानादयः अर्थाः विभक्तीनां भवन्ति। ते अर्थाः अस्माभिः अस्मिन् प्रकरणे पठिष्यन्ते। अतः प्रकरणमिदं तत्र प्रकरणम् अपि भवति इत्यपि वयम् अस्माकं बुद्धौ स्थापयामः। समीचीनं। ततः तत्र कारकविभक्तिः एका भवति, उपपदविभक्तिः अपरा भवति इति मया उक्तं। यद्यपि विस्तरेण अग्रे पठिष्यते, किञ्च सामान्यः परिचयः भवतु। प्राक् परिचयः भवतां स्यादपि, यदि नास्ति तर्हि अपि भवन्तः शृण्वन्ति चेत् अत्र स्पष्टता भवति। तत्र कस्यचित् पदविशेषस्य योगे विहिता या विभक्तिः भवति सा उपपदविभक्तिः भवति। यथा तत्र नमः शिवाय इत्युच्यते। शिवाय नमः, तत्र शिव इति शब्दात् चतुर्थी विभक्तिः भवति, एकवचनं च तत्र भवति। सम्यक्। परन्तु सा विभक्तिः तत्र सम्प्रदानविभक्तिः नास्ति, नाम सा चतुर्थी तत्र सम्प्रदाने नास्ति इति अवधानं कर्तव्यं। परन्तु नमः इति किञ्चन पदं वर्तते, तस्य योगे एषा विभक्तिः विधीयते अथवा विहिता भवति अथवा प्रयुज्यते इति कृत्वा एषा विभक्तिः उपपदविभक्तिः वर्तते। तथा तत्र प्रतिकारकविभक्ति आदाय वयम् अग्रे प्रायशः कर्मणः आरभ्य तत्र उपपदविभक्तीनां विषये अपि पठिष्यामः। समीचीनम्। इति एतावान् विषयः सद्यः प्रकृते कारकस्य प्राक् परिचयत्वेन अस्माभिः नूनमेव ज्ञेयः वर्तते। यद्यपि इदं तु अतीव सरलतया सिद्धान्तकौमुदीग्रन्थस्य मूलस्य अवगमनं यथा स्यात्, तदर्थं वयम् एकैकमपि अंशम् अत्रत्यमस्य प्रकरणस्य अतीव विरलतया सरलतया च अत्र अवगन्तुं प्रयतिष्यामहे, अथवा सरलतया वक्तुं प्रयतिष्यामहे। समीचीनम्। तत्र अथकारकप्रकरणम् इत्युक्त्वा तत्र व्याख्याता किं कथयति तद् एकवारं पठनीयं। कथयति व्याख्याता, अथकारकप्रकरणारम्भः, नाम कारकप्रकरणस्य अयम् आरम्भः जातः। कथयति, तदेवं ज्ञाप्रातिपदिकात् इत्यधिकृत्य विहिताः स्वादिप्रत्ययाः सप्रपञ्चं निरूपिताः। एवं खलु? ज्ञाप्रातिपदिकात् इति अधिकृत्य, नाम अस्मिन् अधिकारे विहिताः स्वादिप्रत्ययाः, ये केऽपि स्वादिप्रत्ययाः सन्ति, सप्रपञ्चं निरूपिताः, नाम ते सप्रपञ्चम् उक्ताः। स्वादिषु अपि केचन एव एतावता निरूपिताः वर्तन्ते, सर्वे न। यतोहि स्वादिषु तत्र नाम स्वौजसमौट् इत्यतः आरभ्य, इत्यस्य सु इत्यतः आरभ्य पञ्चमाध्यायस्य समाप्तिं यावत् स्वादयः भवन्ति। एवं खलु? तर्हि पञ्चमाध्यायस्य तु इतोपि अस्माभिः स्पर्शः एव न कृतः वर्तते। सः तु अध्यायः तत्र अग्रे आगमिष्यति। नाम तद्धितप्रकरणसमये तत्सम्बद्धानां सूत्राणाम् अपेक्षा भविष्यति खलु? तर्हि स्वादिप्रत्ययः सप्रपञ्चं निरूपयति, नाम सुऔजस् अमौषस् इत्यादयः शब्दाधिकारे, किञ्च टाप् चाप् डाप् ङीप् ङीष् ङीन् इत्यादयः च स्त्रीप्रत्ययाधिकारे ते प्रत्ययाः स्वरूपं सप्रपञ्चं निरूपिताः, नाम तत्र सम्यक्तया तत्र व्याख्यानं कृत्वा निरूपिताः इति भावः। तेषां निरूपणं कृतं, नाम सप्रपञ्चं, नाम सर्वविधरीत्यापि तत्र निरूपणं कृतम् इति। एवं खलु? अग्रे कथयति व्याख्याता,
तत्र प्रथमादिसप्तम्यन्तविभक्तीनाम् अर्थविशेषव्यवस्था दर्शयितुम् उपक्रमते इति। नाम प्रथमादिसप्तम्यन्तविभक्तीनां नाम प्रथमा इत्यतः आरभ्य सप्तविभक्तीनां तत्र सप्तम्यन्तसप्तविभक्तीनां नाम सप्तम्यन्ताः सप्तविभक्तयः याः वर्तन्ते तसूजस् इति प्रथमाटौ अमौक्षस् इति द्वितीया एवं तृतीया चतुर्थी पञ्चमी षष्ठी सप्त एवं खलु। अतः विभक्तीनाम् अर्थः कथनीयः वर्तते अतः ताम् अर्थविशेषव्यवस्थां दर्शयितुं प्रकृते उपक्रमते नाम आरम्भं करोति। अतः अग्रे सूत्रं पठति तत्र व्याख्याता इङ्गितं करोति प्रातिपदिकार्थ मूले उच्यते प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति अस्ति। तत्र अग्रे सूत्रार्थः पठिष्यते। प्रातिपदिकार्थमात्रे लिङ्गमात्राद्याधिक्ये संख्यामात्रे च प्रथमा स्यात् एवम् अग्रे सूत्रस्य अस्य अर्थं वयं पठिष्यामः। विभक्तिक्रमेण अत्र सूत्राणि व्याख्यातानि वर्तन्ते इत्यपि स्मर्तव्यम्। तत्र अष्टाध्याय्यां तु तावत् अपादानम् इत्याख्यं कारकम् आदौ भवति, तदनन्तरम् अन्यानि कारकाणि भवन्ति। अत्र तु नाम विभक्तिक्रमशः नाम विभक्तिक्रमेण नाम प्रथमादौ तदनन्तरं द्वितीया तदनन्तरं तृतीया अपि च सा उपपदविभक्तिः अपि क्रमशः एव उच्यते। तत्सर्वं वयम् अग्रे पठिष्यामः। तत्र सूत्रार्थः ज्ञातः भवतु। ततः पूर्वं तत्र को नाम प्रातिपदिकार्थः इत्येतस्मिन् विषये मूले चर्चा क्रियमाणा वर्तते। व्याख्यातरा अपि वक्ष्यते। यतोहि प्रातिपदिकार्थे लिङ्गपरिमाणवचनमात्राद्याधिक्ये इति अग्रे सूत्रार्थः अवलोकयिष्यते खलु। अतः तत्र चत्वारः विषयाः ये सूत्रे उक्ताः प्रातिपदिकार्थः लिङ्गं परिमाणं वचनं च ते चत्वारः अपि विषयाः विशिष्टं समासं दृष्ट्वा कथं सूत्रार्थत्वेन अस्माभिः गृहीताः भवन्ति तत्सर्वं वयम् अचिरेण द्रक्ष्यामः। विग्रहादिकमपि अस्य पश्चात् करिष्यामः। यतोहि सूत्रे प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे इति एकं पदं भवति सप्तम्यन्तम्। अस्य विग्रहः अचिरेण ज्ञास्यते द्रक्ष्यते अस्माभिः। ततः प्रथमा इति प्रथमान्तं भवति। एवं खलु। अस्तु, कथयति व्याख्याता ननु प्रवृत्तिनिमित्तं व्यक्तिश्च इति द्विकं प्रातिपदिकार्थः। तत्र महाभाष्यग्रन्थे प्रातिपदिकस्य अर्थाः तत्र द्वौ अर्थौ भवतः त्रयः भवन्ति चत्वारः भवन्ति पञ्च भवन्ति एवं रीत्या उक्तं वर्तते। तर्हि तत्र उच्यते प्रवृत्तिनिमित्तं व्यक्तिश्च इति द्विगं प्रातिपदिकार्थः। नाम तत्र प्रातिपदिकार्थः द्विधा भवति। द्विकम् अर्थात् तत्र प्रातिपदिकार्थः द्विविधः भवति इति भावः। किमुक्तं प्रवृत्तिनिमित्तं व्यक्तिश्च। तर्हि प्रवृत्तिनिमित्तं नाम
तत्र जातिः अपि च व्यक्तिः तु साक्षात् उक्तव्यः व्यक्तिः अथवा प्रवृत्तिनिमित्तशब्देन प्रकृते स्वार्थः इत्यपि वक्तुं शक्यते। स्वार्थः व्यक्तिः, स्वस्य अर्थः स्वार्थः, स्वार्थः व्यक्तिः इति अर्थद्वयं प्रातिपदिकस्य भवति। एवं खलु? अग्रे कथ्यते प्रवृत्तिनिमित्तं व्यक्तिः लिङ्गं चेति त्रिकं प्रातिपदिकार्थः। अर्थात् स्वार्थः प्रवृत्तिनिमित्तम् अर्थात् स्वार्थः व्यक्तिः लिङ्गं च इति त्रिकं प्रातिपदिकार्थः। नाम एवं रीत्या त्रयः प्रातिपदिकार्थाः भवन्ति। एवं खलु? पूर्वं तु प्रातिपदिकार्थौ द्वौ भवतः इति उक्तं। तत्र प्रवृत्तिनिमित्तम् अर्थात् तत्र स्वार्थः अपि च व्यक्तिः, यत्र त्रयः प्रातिपदिकार्थाः भवन्ति तत्र प्रवृत्तिनिमित्तं व्यक्तिः लिङ्गं च इति त्रिकं प्रातिपदिकार्थः इत्युच्यते। त्रिकम् अर्थात् त्रयाणां तत्र समूहविशेषः। एवमेव द्विकम् इत्यपि। अग्रे उच्यते प्रवृत्तिनिमित्तं व्यक्तिः लिङ्गं संख्या चेति चतुष्कं प्रातिपदिकार्थः इत्यपि उच्यते भाष्ये। प्रवृत्तिनिमित्तम् अर्थात् स्वार्थः व्यक्तिः लिङ्गं संख्या एवं चतुष्कं प्रातिपदिकार्थः, नाम एते चत्वारः प्रातिपदिकार्थाः भवन्ति इत्यपि कश्चन पक्षः। तदनन्तरं प्रवृत्तिनिमित्तं व्यक्तिः लिङ्गं संख्या कारकञ्च इति पञ्चकं प्रातिपदिकार्थः। नाम प्रवृत्तिनिमित्तम् अर्थात् स्वार्थः व्यक्तिः लिङ्गं संख्या कारकम् एते पञ्चप्रातिपदिकस्य अर्थाः भवन्ति। कथयति इत्येते पक्षाः सरूपाणामेकशेषे विभक्तौ स्त्रियाम् इत्यादिसूत्रेषु भाष्ये स्थिताः मञ्जूषायां प्रपञ्चिताश्च। नाम महाभाष्यग्रन्थे एवं नाम द्वौ प्रातिपदिकार्थौ भवतः त्रयः भवन्ति, चत्वारः भवन्ति अथवा पञ्च भवन्ति इत्येवं रीत्या एते पक्षाः महाभाष्यग्रन्थे स्थिताः वर्तन्ते। प्रपञ्चिताश्च मञ्जूषायां प्रपञ्चिताः, नाम मञ्जूषाग्रन्थे व्याकरणसिद्धान्तमञ्जूषा इति मञ्जूषाग्रन्थः यः वर्तते तस्मिन् ग्रन्थे प्रपञ्चिताः, नाम तत्र सम्यक्तया तेषां विवरणं कृतं प्रदत्तं वर्तते इति भावः। नाम एते भिन्नभिन्नपक्षाः वर्तन्ते। कथयति तत्र त्रिकादिपक्षेषु लिङ्गस्यापि प्रातिपदिकार्थत्वात् पृथग्ग्रहणं व्यर्थम् इति। तत्र वस्तुतः त्रिकादि नाम त्रयः प्रातिपदिकार्थः अथवा ततोपि अधिकाः प्रातिपदिकार्थाः भवन्ति इत्येवं रीत्या यदि अङ्गीकुर्मः तर्हि लिङ्गं संख्या इत्येतद्द्वयं यद्वर्तते तयोः प्रातिपदिकार्थे अन्तर्भावः भवत्येव खलु। तर्हि प्रकृतसूत्रं नाम इदं यत् सूत्रं वर्तते तस्मिन् सूत्रे लिङ्गं वचनं च इत्यनयोः ग्रहणस्य प्रयोजनं नास्ति खलु। लिङ्गं वचनं च इत्यनयोः ग्रहणं किमर्थं कर्तव्यं? यतोहि भिन्नाः पक्षाः वर्तन्ते, प्रातिपदिकार्थाः उक्ताः वर्तन्ते। पञ्चकं प्रातिपदिकम् इति यदि कथयामः तर्हि तत्र प्रातिपदिकार्थे संख्या अपि अन्तर्भवति, लिङ्गमपि अन्तर्भवति, एवं खलु। तर्हि लिङ्गपरिमाणवचनमात्रे प्रथमा इति प्रातिपदिकार्थे एव लिङ्गमपि अन्तर्भवति, प्रातिपदिकार्थे एव वचनमपि अन्तर्भवति इति कृत्वा नाम विभिन्नाः पक्षाः ये वर्तन्ते, पञ्चप्रातिपदिकार्थाः वर्तन्ते, चत्वारः वर्तन्ते अथवा त्रयः वर्तन्ते इति कृत्वा यदा प्रातिपदिकार्थे एव लिङ्गवचनयोः अपि अन्तर्भावः वर्तते तर्हि पृथक्तया अनयोः ग्रहणं सूत्रे किमर्थं? व्यर्थं खलु। परन्तु व्याख्याता तु एकमेव आदाय कथयन्नस्ति। किं पश्यन्तु, तत्र त्रिकादिपक्षेषु लिङ्गस्यापि प्रातिपदिकार्थत्वात् तत्र लिङ्गस्यापि वचनस्यापि इत्यपि वक्तुं शक्यते। यद् वचनं न अर्थात् संख्यापि एकः प्रातिपदिकार्थः भवति इति उक्तं खलु।
अतः व्याख्यातुः एतां पङ्क्तिं सम्यक्तया अवगन्तुं तत्र वचनमपि अन्तर्भावयन्तु। वचनम् अर्थात् संख्या इति अग्रे वक्ष्यते, एवं खलु। तर्हि पृथक्तया लिङ्गस्यापि किञ्च वचनस्यापि ग्रहणं यत् सूत्रं कृतं वर्तते तद्व्यर्थं खलु, तस्य किमपि प्रयोजनं नास्ति खलु इति अत्र उच्यमानं वर्तते। एवं किल इत्यतः आह आम् एतदपि अवधानं कर्तव्यं। पञ्चप्रातिपदिकार्थाः ये पठिताः तत्र परिमाणं नास्ति, अतः परिमाणं भवतु। प्रातिपदिकार्थपरिमाणमात्रे प्रथमा इति वा उच्यताम्, वा न वा? लिङ्गं वचनं च इत्यनयोः ग्रहणस्य अपेक्षा नास्ति, यतोहि भाष्ये प्रातिपदिकार्थाः उक्ताः वर्तन्ते, अथवा तत्र भिन्नभिन्नमतानि वर्तन्ते, द्विकं त्रिकं चतुष्कं पञ्चकं। तत्र वचनमपि अन्तर्भवति, लिङ्गमपि अन्तर्भवति। तर्हि लिङ्गं स्वयमेकः प्रातिपदिकार्थः अस्ति, वचनमपि प्रातिपदिकार्थः अस्ति, अतः लिङ्गम् इत्यस्य वचनम् इत्यस्य च प्रातिपदिकार्थग्रहणेनैव ग्रहणं भवति, पृथक्तया अनयोः ग्रहणं सूत्रे नैव कर्तव्यम् इत्युच्यते। इत्यतः अतः कथयति न कः नाम प्रातिपदिकार्थः इति आदौ ज्ञेयम् इति स्पष्टतया नाम तत्र करोति। नाम प्रातिपदिकार्थो नाम कः इति उच्यते। नीयते इति मूले उक्तं खलु, नियतोपस्थितिकः प्रातिपदिकार्थः इत्युक्तं खलु। कथयति नियता उपस्थितिः यस्य इति विग्रहः उच्यते। व्याख्यात्र नियता उपस्थितिः यस्य सः नियतोपस्थितिकः कोऽर्थः? नियता उपस्थितिः यस्य, कस्य उपस्थितिः इति चेत् तद् इतोपि स्पष्टीकुर्वन् कथयति अग्रे। अस्य प्रातिपदिकार्थस्य लक्षणं यदुक्तं तस्य अर्थम् इतोपि विस्तरेण कथयति। किं कथयति? यस्मिन् प्रातिपदिके उच्चारिते यस्यार्थस्य नियमेन उपस्थितिः सः तदर्थः इत्यर्थः। यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः भवति, एवं खलु। सः अर्थः तदर्थः नाम प्रातिपदिकार्थः भवति इत्यर्थः इति भावः। यथा राम इति प्रातिपदिके उच्चारिते सति यस्य अर्थस्य उपस्थितिः, कस्य अर्थस्य उपस्थितिः भवति? दशरथनन्दनः धनुर्धारी रावणस्य हन्ता इति कश्चन अर्थः बुद्धौ उपस्थितः भवति, अथवा अस्माकं वा कश्चन मित्रं वर्तते, सः मम सहपाठी अस्ति, मम पार्श्वस्थग्रामे तस्य गृहं वर्तते, तस्य एवम् आकृतिः वर्तते, सः सम्यक् पठति, सम्यक् क्रीडति इत्यादयः अर्थाः बुद्धौ उपस्थिताः भवन्ति, एवं खलु। अतः यस्मिन् प्रातिपदिके उच्चारिते यस्यार्थस्य नियमेन उपस्थितिः भवति सः प्रातिपदिकार्थः भवति इति उच्यते। सम्यक् कथयति। एवञ्च तटः तटीतटम् इत्यादि अनियतलिङ्गेषु नियमेन कस्यापि लिङ्गस्य उपस्थित्यभावात् प्रातिपदिकार्थशब्देन अग्रहणात् पृथक् लिङ्गग्रहणम् आवश्यकमिति भावः इति। तर्हि तत्र लिङ्गग्रहणम् अथवा तत्र वचनग्रहणं कुतः? एवं खलु कथयति तटः तटीतटम् इति। इत्याद्यनियतलिङ्गेषु नाम यस्य शब्दस्य निश्चितम् एकं लिङ्गं नास्ति। एवं खलु तटशब्दे उच्चारिते सति कस्यचित् अर्थस्य बोधः बुद्धौ जायते। नदीतीरे नद्याः समीपे विद्यमानः भूभागविशेषः, एवं खलु। परन्तु तस्य किं लिङ्गमिति पृच्छामश्चेत् तस्य एकं किमपि नियतलिङ्गं नास्ति। तटः इति पुंसि अपि व्यवह्रियते, तटी इति स्त्रियामपि व्यवह्रियते, तटम् इति नपुंसकलिङ्गे अपि व्यवह्रियते, एवं खलु।
कथयति इत्याद्यनियतलिङ्गेषु नियमेन कस्यापि लिङ्गस्य उपस्थित्यभावात् नाम प्रकृते तु नियमेन कस्यचित् उपस्थितिः न भवति खलु यस्मिन् प्रातिपदिके उच्चार्यते यस्यार्थस्य अर्थस्य नाम तत्र तद् जातिव्यक्तिः लिङ्गं संख्याकारकम् इति सर्वेपि अर्थाः उपस्थिताः भवन्ति खलु परन्तु नियततया भवन्ति एवं खलु राम एषः पुल्लिङ्गः धनुर्धारी दशरथनन्दनः अस्य एतादृशी व्यक्तिः वर्तते मानवत्वम् अस्मिन् काचित् जातिः वर्तते मानव अपि च तस्य काचित् संख्या बुद्धौ स्फुरति लिङ्गं पुल्लिङ्गः वर्तते लिङ्गं बुद्धौ स्फुरति कारकत्वमपि तस्य बुद्धौ स्फुरति सः कर्ता वा तस्मिन् सन्दर्भे सः सम्प्रदानं वा करणं वा इति तदपि सर्वं बुद्धौ स्फुरति परन्तु नियततया स्फुरेत् अत्र नियततया किञ्चन एकं लिङ्गं न भवति क्व तटशब्दस्य उच्चारणे सति अतः कथयति कस्यापि लिङ्गस्य उपस्थित्यभावात् यानि लिङ्गमपि प्रातिपदिकस्य अर्थः एव अस्ति खलु एवं खलु तत् लिङ्गस्य उपस्थित्यभावात् नाम किञ्चन एकं लिङ्गं तत्र निश्चयेन नाम निश्चिततया उपस्थितं न भवति तस्य अनेकलिङ्गत्वं वर्तते अथवा लिङ्गं तस्य स्थिरं नास्ति एकमेव लिङ्गं नास्ति बहूनि लिङ्गानि वर्तन्ते स्त्रीलिङ्गमपि पुल्लिङ्गमपि अस्ति स्त्रीलिङ्गमपि वर्तते नपुंसकलिङ्गमपि वर्तते कथयति उपस्थित्यभावात् प्रातिपदिकार्थशब्देन अग्रहणात् नाम प्रातिपदिकार्थशब्देन तस्य ग्रहणं कर्तुं न शक्यते कुतः यतोहि नियततया तत्र यस्मिन् प्रातिपदिके उच्चारिते सति यस्यार्थस्य नाम प्रकृते प्रातिपदिकस्य ये अर्थाः वर्तन्ते तेषु लिङ्गमपि यः अर्थः वर्तते तस्य नियततया नाम नित्यतया कस्यचित् एकस्यैव लिङ्गस्य उपस्थितिः न जायते अतः तथा तु नास्ति यतोहि प्रातिपदिकार्थस्य लक्षणं कृतं वर्तते इदं ग्रन्थकारस्य दृष्ट्या इदं लक्षणं कृतं वर्तते किं नियतोपस्थितिकः प्रातिपदिकार्थः यद्यपि अत्र विदुषां वैमत्यं वर्तते नागेशः प्रातिपदिकार्थम् एतं न स्वीकरोति सः प्रकारान्तरेण प्रातिपदिकार्थस्य लक्षणं कथयति परन्तु ते विषयाः तत्तत् ग्रन्थस्थाः तत्तत् ग्रन्थे एव द्रष्टव्याः अस्माभिः सद्यः एतस्य ग्रन्थकारस्य दृष्टिं पुरस्कृत्य प्रकृते अध्येतव्यं वर्तते इत्यपि न विस्मर्तव्यम् समीचीनम् अस्तु तर्हि नियतोपस्थितिकः प्रातिपदिकार्थः नाम नियततया उपस्थितिः स्यात् नित्यतया उपस्थितिः स्यात् कस्यचित् प्रातिपदिकस्य अर्थस्य प्रातिपदिकार्थे लिङ्गमपि अन्तर्भवति चेत् तस्य लिङ्गस्य तत्र एकस्य एव लिङ्गस्य उपस्थितिः काचित् तत्र भवेत् इति यदि न तर्हि तत्र प्रातिपदिकार्थत्वं न भवति इति उच्यते कथयति प्रातिपदिकार्थशब्देन अग्रहणात् नाम प्रातिपदिकार्थशब्देन लिङ्गस्य ग्रहणं कर्तुं न शक्यते तटः तटि तटम् इत्यादिषु यतोहि तटशब्दे उच्चार्यते सति कस्यचन नाम नियतोपस्थितिकः प्रातिपदिकार्थः इति यदुक्तं कस्यचन एकस्य एव अर्थस्य नियततया एकस्य एव लिङ्गस्य नियततया उपस्थितिः न भवति आम् अन्ये अर्थाः तत्र कदाचित् उपस्थिताः भवेयुः अपि तत्र क्लेशो नास्ति व्यक्तिः वा संख्या वा एवं खलु ते अर्थाः कदाचित् उपस्थिताः भवेयुरपि परन्तु लिङ्गं नियततया उपस्थितं न भवति यतोहि एकमेव लिङ्गं नास्ति त्रीण्यपि लिङ्गानि तत्र उपस्थितानि जायमानानि वर्तन्ते परन्तु तथा न भवेत् किञ्चन एकमेव लिङ्गं प्रातिपदिकस्य अर्थभूतं यद् वर्तते तस्य एकस्यैव नियततया उपस्थितिः स्यात् अतः नियततया लिङ्गं तत्र तटः तटितटम् इत्यादिषु न ज्ञायमानं भवति इति कृत्वा पृथक्तया लिङ्गग्रहणम् आवश्यकं लिङ्गादिग्रहणम् आवश्यकम् एवमेव वचनग्रहणमपि कुतः तद्विषये अग्रे मूले युगपदेव अग्रे वक्ष्यते तत्र वचनम् अपि प्रातिपदिकार्थेषु अन्तर्भवति खलु तथापि नाम संख्या वचनं नाम संख्या तथापि वचनग्रहणं कृतं किमर्थं कृतं तद् मूले एव अग्रे वक्ष्यते उक्तार्थानामप्रयोगः इति न्यायः यथा न प्रवर्तेत तस्य बाधनाय वचनग्रहणं कृतं वर्तते तदग्रे वक्ष्यते लिङ्गग्रहणं कुतः तत्तु
प्रतिपाद्यमानम् अस्ति एव। किञ्च परिमाणग्रहणं तु पञ्चप्रातिपदिकेषु नान्तर्भवति इति चेत् परिमाणग्रहणं कृतं वर्तते, तस्मिन् विषये अपि विस्तरेण अग्रे चर्चा भविष्यति, एवं खलु। अतः पृथक् लिङ्गग्रहणम् आवश्यकम् इति तत्र उक्तम्। तर्हि लिङ्गग्रहणं कुतः कृतं, वचनग्रहणं कुतः कृतम्, एतत् सर्वं यद्यपि प्रातिपदिकार्थे अन्तर्भवति, परन्तु नियतोपस्थितिकः प्रातिपदिकार्थः इति प्रातिपदिकार्थस्य लक्षणमुक्तं तदपि तत्र सङ्गतं भवतु। यदि तन्नास्ति, अनेकलिङ्गत्वं वर्तते, तर्हि लिङ्गग्रहणं पार्थक्येन कर्तव्यं, यतोहि प्रातिपदिकार्थेन एव शुद्धेन तस्य ग्रहणं भवितुं नार्हति, यतोहि नियततया तट इत्यादिषु तस्य नियततया तट इत्यादिषु प्रातिपदिकेषु उच्चारितेषु कस्यचन लिङ्गस्य नियततया उपस्थितिर्न जायते इति। अतः लिङ्गग्रहणम् आवश्यकमिति भावित्युक्तं। समीचीनम्। एवं तर्हि एतावता सूत्रस्य विग्रहादिकं प्रदर्शयेयम् इत्यतः पूर्वं कः नाम प्रातिपदिकार्थः इति व्याख्यात्रा आदौ एव उक्तः, मूले ग्रन्थकारेणापि आदौ एव उक्तः। नाम प्रातिपदिकार्थः नाम कः इति चर्चां विधाय ततः परमेव ग्रन्थकारः मूले अपि विग्रहविषये चर्चां कुर्वन्नस्ति। व्याख्यात्रा अपि अधुनैव विग्रहविषये चर्चा क्रियमाणा वर्तते। तत्र कथयति मात्रशब्दस्य वचनशब्देन एव अन्वयभ्रमं वारयति इति। एवं खलु। तत्र मात्रशब्दः यः श्रूयते प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे इति मात्रे इति अस्ति खलु अन्ते, तस्य वचन इत्यनेन सह एव अन्वयः वर्तते, नाम सम्बन्धः वर्तते इति नास्ति। प्रत्येकम् अन्वयः इति उक्तं मूले। मात्रशब्दस्य प्रत्येकं योगः नाम अन्वयः सम्बन्धः वा। कथयति विग्रहं कथयति प्रातिपदिकार्थश्च लिङ्गञ्च परिमाणञ्च वचनञ्चेति द्वन्द्वः, एवं खलु। प्रातिपदिकार्थलिङ्गपरिमाणवचनानि एवम् इतरेतरयोगद्वन्द्वः भवति आदौ तु, सम्यक्। तदनन्तरं प्रातिपदिकार्थलिङ्गपरिमाणवचनानि एव प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रम् इति अस्वपदविग्रहः, नाम अस्य अस्वपदविग्रहः भवति। एव इति तु समस्तपदे न श्रूयते खलु। प्रातिपदिकार्थलिङ्गपरिमाणवचनानि एव एवरीत्या एव इति यत् तत्र विग्रहस्य द्वितीये घट्टे एव इति शब्दः यः उच्यमानः वर्तते, सः तु मूले तत्पदं तु समस्तपदे न श्रूयते इति कृत्वैव अस्वपदविग्रहः एषः उच्यते। अस्मिन् विषये विस्तरेण चर्चा अग्रे करिष्यते, एवं खलु। कथयति मात्रशब्दोऽवधारणे, नाम मात्रशब्दः अत्र अवधारणार्थे वर्तते। कथयति मात्रं कार्त्स्ने अवधारणे इत्यमरः। ततः कः अर्थः लभ्यते, अर्थात् प्रातिपदिकार्थमात्रे लिङ्गाधिक्यमात्रे परिमाणाधिक्यमात्रे वचनाधिक्यमात्रे च प्रथमा विभक्तिः भवति इति अर्थः लभ्यते। कथं नाम मात्रशब्दस्य प्रत्येकमपि पदेन सह योगः भवति इत्यत्र किं विनिगमकम्, एवं खलु। इति चेत् तत्र कश्चन न्यायः। द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते, नाम द्वन्द्वस्य अन्ते यत् पदं श्रूयते तद् द्वन्द्वघटितेन प्रत्येकेन पदेन सह सम्बध्यते इति भावः। अत्र द्वन्द्वः प्रातिपदिकार्थलिङ्गवचनं परिमाणवचन
परिमाणवचनानि प्रातिपदिकार्थलिङ्गपरिमाणवचनानि इति द्वन्द्वः वर्तते। अस्य द्वन्द्वस्य अन्ते मात्रशब्दः प्रयुक्तः वर्तते। अतः अयं मात्रशब्दः तदेव तं न्यायं पुरस्कृत्य कः न्यायः? द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकम् अभिसम्पद्यते। अतः मात्रशब्दस्य अत्र प्रत्येकं पदेन सह अन्वयः अथवा सम्बन्धो भवति इति भावः। अतः अयमर्थः लभ्यते। प्रातिपदिकार्थमात्रे लिङ्गमात्राधिक्ये परिमाणमात्राधिक्ये वचनमात्राधिक्ये च प्रथमा विभक्तिः भवति इति अर्थः लभ्यते। तर्हि एवम् एतादृशः समासः केन सूत्रेण समासविधायकं सूत्रं किम् इति जिज्ञासायां कथयति व्याख्याता किं मयूरव्यञ्जकादयश्च इति नित्यसमासः। अग्रेव समासप्रपञ्चने एव इदम् अपि अस्माभिः पठिष्यते। एतेन सूत्रेण नित्यतया अत्र समासः भवति, विग्रहो न भवति। विग्रहस्तु तत्र अस्वपदविग्रहत्वेनैव विग्रहः अवलोक्यते। कः? प्रातिपदिकार्थलिङ्गपरिमाणवचनानि एव प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रम् इति, तस्मिन् प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे इति भावः। अस्वपदविग्रहः तत्र यत्र भवति, यस्य समस्तपदस्य अस्वपदविग्रहः भवति, सः नित्यसमासः भवति इति अग्रे पठिष्यते अस्माभिः विस्तरेण। स्वपदविग्रहः यः भवति तत्र तु वाक्यमपि भवति समासोऽपि भवति इति उभयमपि भवति इति सर्वमपि समग्रापि एषा व्यवस्था अस्माभिः अग्रे तत्र समासनिरूपणावसरे पठिष्यते। किञ्चित् आधारभूतः परिचयः यदि भवताम् इतः प्राक्तनः वर्तते तर्हि उत्तमम्, अन्यथा प्रकृते किञ्चित् श्रुत्वा बुद्धौ स्थापनीयं। विस्तरेण तु स्पष्टता समासेषु भविष्यति। भवतु नाम। आम्, तदेव कथयन्नस्ति अग्रे। मात्रशब्दस्य द्वन्द्वान्ते श्रूयमाणत्वात् प्रातिपदिकार्थे लिङ्गे परिमाणे वचने च प्रत्येकम् अन्वयः इत्यर्थः। नाम स एव न्यायः अत्र ध्वनयितुम् इष्टः वर्तते व्याख्यातुः। द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते इति यद्मया उक्तं। कथयति? वचनं सङ्ख्येति वक्ष्यति। वचनं तु सङ्ख्या, वचनम् इत्यनेन सङ्ख्या इति विवक्षितं वर्तते। तत् सर्वम् अग्रे वक्ष्यति। सम्यक् कथयति? ननु प्रातिपदिकार्थमात्रे लिङ्गमात्रे परिमाणमात्रे सङ्ख्यामात्रे च प्रथमा इति अनुपपन्नम्। एवं सूत्रार्थः यदि विवक्षितः तर्हि सः सूत्रार्थः न युज्यते, न सिद्ध्यति, उपपत्तिर्न जायते एवं सूत्रार्थस्य। कुतः? कथयति? लिङ्गादीनां केवलानां प्रातिपदिकार्थं विना क्वापि अनुपस्थितेः। एवं खलु? लिङ्गानि यानि वर्तन्ते, लिङ्गं वा परिमाणं वा वचनं वा यत् वर्तते तद् प्रातिपदिकार्थं विना तु क्वापि स्वातन्त्र्येण स्वकीयाम् उपस्थितिं नार्हन्ति। एते त्रयः विषयाः ये वर्तन्ते, लिङ्गं परिमाणं वचनं च। प्रातिपदिकार्थः आदौ अपेक्षितः, तदनन्तरमेव एतेषामपि उपस्थितिः भवति। कथयति? क्वापि अनुपस्थितेः इत्याशङ्क्य अत एव बाधकात् लिङ्गमात्रे अधिके इति विवक्षितम् इति अभिप्रेत्य व्याचष्टे इति। अत एव बाधकात् लिङ्गमात्रे नाम तत्र प्रातिपदिकार्थं विना लिङ्गस्य उपस्थितिः, लिङ्गादीनां तत्र क्वापि उपस्थितिरेव न भवति। प्रातिपदिकार्थत्वस्य तत्र अपेक्षा, प्रातिपदिकार्थादौ अपेक्षितः भवति, तदैव तत्र लिङ्गादीनामपि उपस्थितिः भवितुम् अर्हति। प्रातिपदिकार्थः आधारभूतः वर्तते, तद्विना लिङ्गादीनाम् उपस्थितिरेव न जायते। मानव तत्र प्रातिपदिकस्य अभावः, प्रातिपदिकार्थस्य अभावः अथवा प्रातिपदिकार्थस्य सत्तां विना
अथवा प्रातिपदिकार्थस्य सत्तायाः अभावः लिङ्गादीनाम् उपस्थितौ बाधकः भवति। अर्थात् प्रातिपदिकार्थः अपेक्षितः, तदनन्तरमेव लिङ्गादीनामपि उपस्थितिः भवति। प्रातिपदिकार्थः एव नास्ति तर्हि लिङ्गादीनामपि कथम् उपस्थितिः भवेत्? साक्षात् लिङ्गं कथं ज्ञातं भवेत्? यावत् पर्यन्तं प्रातिपदिकं किं वर्तते, तस्य प्रातिपदिकस्य अर्थस्य च परिचयः यावत् पर्यन्तम् अस्माकं न स्यात् वा न वा? व्याचष्टे किं व्याचष्टे किं कथयति? किं बाधकात् लिङ्गमात्रे अधिके इति विवक्षितं, नाम तत्र लिङ्गमात्राधिक्यम् इति विवक्षितं वर्तते। नाम प्रातिपदिकार्थे सति लिङ्गाधिक्यं, परिमाणाधिक्यं, वचनाधिक्यं वा यदि वर्तते, एवं खलु, तत्रापि प्रथमा विभक्तिः भवतु, एतदर्थं लिङ्गादीनां ग्रहणं कृतं वर्तते। नाम तदेव उक्तं खलु पूर्वं, नाम यस्मिन् प्रातिपदिके उच्चार्यते यस्य अर्थस्य नियमेन उपस्थितिः भवति, तत्र नियततया उपस्थितिः भवतु, एवं खलु। यत्र तटः तटितटम् इत्यादिषु नियततया उपस्थितिरेव न भवति, लिङ्गाधिक्यं यत्र भवति, तादृशलिङ्गाधिक्ये गम्यमाने यत्र नियततया उपस्थितिः कस्यचित् एकस्य लिङ्गस्य न जायमाना भवति, तत्रापि तादृश लिङ्गादीनाम् अनियततया उपस्थितौ सत्यामपि प्रथमा विभक्तिः भवतु, एतदर्थं लिङ्गादीनां ग्रहणं कृतं वर्तते इति जागरूकतया अत्र अस्माभिः बुद्धौ स्थापनीयः एषः विषयः। कथयति व्याचष्टे किं कथयति? लिङ्गमात्राद्याधिक्ये इति कथयति अग्रे, लिङ्गमात्राधिक्ये परिमाणमात्राधिक्ये च इत्यर्थः इति, एवं खलु। वचनविषये अपि अग्रे वक्ष्यते, तस्य प्रयोजनमपि युगपदेव अग्रे वक्ष्यते। सूत्रार्थः अधुना द्रष्टुं शक्यः, तत्र पश्यन्तु, प्रातिपदिकार्थमात्रे लिङ्गमात्राद्याधिक्ये, तत्र मात्रादि आदिशब्देन तदेव परिमाणवचनादीनामपि, परिमाणवचनयोः अपि तत्र ग्रहणं कर्तव्यं वा न वा? आधिक्ये नाम एतेषाम् आधिक्ये सत्यपि अग्रे उक्तं सङ्ख्यामात्रे च इति उक्तं खलु। सङ्ख्यामात्रे च, आं संख्या आदिशब्देन संख्या नाम वचनग्रहणं न गृहीतं वर्तते, तस्य भिन्नं प्रयोजनम् अग्रे वक्ष्यते। नाम प्रातिपदिकार्थे सति लिङ्गाधिक्यम् अथवा परिमाणाधिक्यं यदि वर्तते तदा अपि किञ्च वचनमात्रे च, वचनमात्रे सत्यपि प्रथमा विभक्तिः भवति इति उच्यते। वचनमात्रे इति किमर्थं पृथक्तया उच्यमानं वर्तते? इदं रहस्यं। वचनम् इत्यस्य उदाहरणं यदा एकः द्वौ बहवः इत्यादीनि उदाहरणानि यदा साधयिष्यन्ते, तत्र विषयः इतोपि स्फुटः भविष्यति, एवं खलु इति कश्चन विशेषः अत्र उक्तः। ततः एतावता सूत्रार्थः अस्माभिः ज्ञातः। इतोपि सरलतया यदि कथयामः तर्हि प्रातिपदिकार्थे सति लिङ्गमात्राधिक्यं यदि जायमानं वर्तते, तदा प्रातिपदिकार्थे सति परिमाणमात्राधिक्यं यदि जायमानं वर्तते, तदा अपि च वचनमात्रे च प्रथमा विभक्तिः भवति इति सूत्रस्य अर्थः अस्माभिः बुद्धौ स्थापनीयः। समीचीनं। कथयति प्रातिपदिकार्थमात्रे इत्यस्य उदाहरति, नाम इदानीम् उदाहरणं प्रस्तौति। तत्र उच्चैः इत्यादि, उच्चैः नीचैः कृष्णः श्रीः ज्ञानम् इति खलु। उच्चैः इति उच्यते। तत्र तदेव यस्मिन् प्रातिपदिके उच्चार्यते सति साक्षात् कस्यचित् अर्थस्य उपस्थितिः भवति, तादृशशब्दात् प्रथमा विभक्तिः भवति,
खलु नाम तादृशाः शब्दाः अथवा तादृशप्रातिपदिकविशेषः यस्मिन् उच्चार्यते सति नियतरूपेण कस्यचित् अर्थस्य उपस्थितिः जायते। तेभ्यः प्रातिपदिकार्थमात्रे प्रथमाविभक्तिः भवति। उच्चैः नीचैः कृष्णः श्रीः ज्ञानम् इति वर्तते खलु। एतेषु शब्देषु उच्चारितेषु उच्चैः इति वदामः। उच्चैस् इति मूलतः अत्र प्रातिपदिकं वर्तते, एवं खलु। तत्र ऊर्ध्वत्वस्य अर्थस्य बोधः जायते। नीचैः इत्यनेन अधस्त्वस्य अर्थस्य बोधः जायते। यथा उच्चैरुदात्तः नीचैरुदात्तः इत्यादिषु अपि श्रुतं खलु। कृष्णः कस्यचित् अर्थस्य उपस्थितिः भवति, कृष्ण इति उच्चार्यते सति। श्रीः कस्यचित् अर्थस्य उपस्थितिः भवति। ज्ञानं कस्यचित् अर्थस्य, श्रीः अर्थात् लक्ष्मीः सम्पत्तिः, ज्ञानं कस्यचित् अर्थस्य उपस्थितिः भवति। किञ्च अत्र तत्र नियतस्य लिङ्गस्य अपि उपस्थितिः भवति। कृष्णः इत्युच्चार्यते सति नियततया पुल्लिङ्गः एव बुद्धौ उपस्थितः भवति प्रातिपदिकार्थेषु अन्यतमः। श्रीः इत्युच्चार्यते सति स्त्रीलिङ्गम् एव तत्र बुद्धौ उपस्थितं भवति। ज्ञानम् इत्युच्चार्यते सति यत्र अन्येपि प्रातिपदिकार्थाः उपस्थिताः भवन्ति तत्र नियततया नपुंसकलिङ्गत्वमपि उपस्थितं भवति। मानव उच्चैः नीचैः इत्यनयोः अव्ययत्वं वर्तते। अतः अत्र कदाचित् सामान्यः अर्थः अपि उपस्थितः भवति, लिङ्गस्य कदाचित् भानं नापि जायते। अतः प्रकृते एतेषां शब्दानां कस्यचन अर्थस्य उपस्थितिः जायमाना वर्तते। अतः प्रथमाविभक्तिः भवति। उच्चैस् इति अव्ययं वर्तते, ततः सुप्रत्ययः नाम प्रथमाविभक्तिः भवति। सुप्रत्ययः आयाति, सः तस्य अव्ययादाप्सुपः इत्यनेन लोपः भवति। तच्च सूत्रम् अस्माभिः पूर्वं पठितं भवति अव्ययप्रकरणे। अतः सकारः यः भवति तस्य ऋत्वं विसर्गश्च भवति। उच्चैः इति सिद्धं भवति। पदत्वं तस्य सम्पन्नं भवति, प्रथमापेक्षितं वा न वा। प्रातिपदिकार्थे प्रथमा प्रकृते वर्तते। प्रथमां विना पदत्वं कथं सम्पद्येत, परन्तु प्रथमा कस्मिन् अर्थे वर्तते तद् अत्र अस्माभिः पठ्यमानम् अस्ति। मुख्यः विषयः तु सः। विभक्तीनाम् अर्थाः अस्माभिः अत्र पठ्यमानाः वर्तन्ते। सद्यः प्रथमायाः के अर्थाः भवन्ति इति अस्माभिः अत्र पठ्यमानं वर्तते। तद्बुद्धौ स्थापनीयम्, एवं खलु। ततः नीचैस् अत्रापि तथैव। कृष्ण इति अस्ति, प्रथमा आयाति कृष्णः। श्रीः प्रातिपदिकार्थे प्रथमा अस्ति सर्वत्र। अत्र श्रीः, श्री इति प्रातिपदिकं प्रथमा भवति। श्रीः प्रथमायाः अपि एकवचनं भवति। एवं ज्ञानम् इति तदेव सुप्रत्ययः तस्य स्थाने अम् इति भवति। पूर्वरूपादिकं कृत्वा ज्ञानम् इति सिद्धं भवति, एवं खलु। रूपसिद्धिः च भिन्नभिन्नलिङ्गेषु अस्माभिः पूर्वं ज्ञातः वर्तते। एतादृशानां सर्वेषामपि शब्दानां रूपसिद्धिं वयं कृत्वा आगताः अत्र वर्तामहे। यतोहि समग्रं शब्दाधिकारप्रकरणम्, अव्ययप्रकरणं, स्त्रीप्रत्ययप्रकरणं सर्वमपि इतः पूर्वं यदपेक्षितम् एतेषां तत्र रूपाणां साधनाय पञ्चानां तत्सर्वं वयं जानीमः। अत्र तु इदानीं सैद्धान्तिकः विमर्शः अधिकः वर्तते अस्मिन् प्रकरणे। अस्य प्रकरणस्य रूपाणां सिद्ध्यर्थं यद्यदपेक्षितं वर्तते तत्सर्वं वयं पूर्वमेव पठित्वा आगताः स्मः, एवं खलु। अतः कदाचित् बहुषु विचारेषु अत्र असकृतचिन्तनस्य अपेक्षा भवति, असकृतश्रवणस्य अपेक्षा भवति, असकृतपठनस्य अपेक्षा भवति। अतः जागरूकतया एते विचाराः समेपि अस्माभिः बुद्धौ स्थापनीयाः। अग्रेपि अत्र सन्ति विचाराः। अस्मिन् सूत्रे अनेकः विचारः वर्तते। सः विचारः युगपत् अग्रे अस्माभिः पठिष्यते। ते विचाराः पठिष्यन्ते। अद्यतनपाठः तु तावत् अत्रैव अस्माभिः उपसंह्रियते। अतः
मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे प्रथमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।